My name, my name is Sai Chatura. I am from second class. My mother name is Madhavi. My father name is Alok Sai. My my Bhagavad Gita teacher name is Purnima Ma'am. Om Shri Krishnaya Paramatmane Namaha. Shrimad Bhagavad Gita अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच ज्ञायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते शवशः कर्म सर्वं प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य आस्ते मनसा परं इंद्रियार्थविमूढात्मा मिथ्याचारः उच्यते यस्मिन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तस्य विशिष्यते नियतं कुरु कर्म त्वं कर्मज्यायो कर्मणः शरीरयात्रार्पिच्यते तत्प्रसिद्धेद कर्मणः कर्मणो यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय प्रसङ्गः समाचर सह यज्ञस्य दक्षित्वा गुरुवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषवोऽस्मिन् कामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् भोगान् हि यो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायेभ्यः यो भुङ्क्ते सिंह एव सः यज्ञशिष्टासि नः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापाः ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामः मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते तेनेह कश्चन न च सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तोषाचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानमर्थवमर्थव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानो वर्तन्ते मनुष्याः पार्थ सर्वशः
श्रीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः सक्तः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद् विद्वांसथा सक्तः चिकीर्ष्यल्लोकसंग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतिर्क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा यस्वगतज्वरः एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तु न सूयन्तः उच्यन्ते तेऽपि कर्मभिः एतद्रतभ्यो सूयन्तः अनुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृतिज्ञानमानैर्पि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोः न वशमागच्छेत् तौ यस्य प्रतिपन्नौ अर्जुनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय पराजिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एषः रजोगुणसमुद्भवः महाशनो महापापः विद्यानामिह मैदिनं धूमेनाव्रियते वह्निः यथा दंशो मलेन च यतोऽल्भेनावृतो गर्भः तथा तेनेनात्मावृतम् आवृतं ज्ञाननेतेन ज्ञानिनो नित्यवैदिना कामरूपेण कौन्तेय पुरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतद्विमोक्षो यत्येषः ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिष्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना हि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम द्वितीयोऽध्यायः. వెరీ వెరీ గుడ్ నానా, లైక్ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్, చాలా బాగా చెప్పావు. ఓకే, ఎస్త్వాత్మ ఒకసారి చెప్పు. ఎస్త్వాత్మ నాకు వినిపించలేదు, అదొక్కటి చెప్పు. ఎస్త్వాత్మరతిరేవ స్యాత్ यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते. వెరీ గుడ్. ఓకే, ఆల్ ద బెస్ట్ ఫర్ నెక్స్ట్ చాప్టర్. ఓకే, డూ వెల్. జై గురుదత్త. जय गुरुदत्त.